सुहास्य कंता कन्थापि समाला दण्डकमण्डलोदर कड्याङ्कर शक त्रैकुण्य रैत त्रैरौक बालक युगे श्री स्वामी समरतावतारधारकपाय मा ब्रह्मानन्दम् परम सुखदम् केवल ज्ञानमूर्ति द्वन्द्वाधितं गगनसदृशम् तत्त्वमस्यादिम् एकं नित्यं विमलमासरभूता बाबा तिगुणरहितं सद्गुरो नमामि गुरुरब्रह्मा गुरोरविष्णु गुरु ब्रह्म तस्मै श्रीगुरवे नमः सद्गुरु स्वामी समर्थ महाराज देवताभ्यो नमः अवरणाते तुलसीपत्रं समर्पयामि सद्गुरु स्वामी महाराज देवताभ्यो नमः आसनाते तुलसीपत्रं समर्पयामि

पूर्वाक् नमस्कारं करोमि ओ देदा त्वं कालत्रितिदा त्वं मूलधारसितो सनत्तम त्वं जडैत्र आत्मता त्वं योगनादायन्तनेत त्वं ब्रह्माच विष्णो समुद्रः समिद्र त्वं अग्निं पायो समसूर्यः समचंद्रवासः ब्रह्मपुरः सरं धाय देवो मजारवणाति तदनन्तरं अशारा परतराय जैनसुदं तरेण रुजदं एतद्मनस्वरूपं गखारपूर्वरूपं मकारो मदरूपं अनुस्वारान्तरूपं विन्दो ജരബപ നാദ സഞ്ജാനംൈതാ സന്ദീ സൈശാധനേശ്ച വിദ്യ ബനകരചേന ച ഗായത്ര ചന്ദ ഗർഭദീ ദേവതാ ഓം നാമകതൈ നമ ഏകദന്തരായ വിത്മഹേ വക്രതുണ്ഡായ ദിമൈ തന്നോദന്തേ പ്രജോഗയാ ഏകദന്തം ചതുർദാ സംപാഷ്മാം കുടദാനഡ ഹൃദാം ചവർദമ്മൈ സേ വിബ്രണം ജഗത ചമ്രക്തം ലംബോദര ശൂർപകർണ കാം രക്തവാസ് സംരക്ത ഗന്ധാനുലച്ഛാംക രക്തപുഷ്പൈസ് പുജ്യം ബദ്ധാനുതാം പലം ദേവ जगत्कार नाम चातु याद प्रभुते पुरुषात्म एवं धा स योगे योगनाम नमो नमः नमो गणप नमो ब्रमत्म नमस्तम एक विघ्नाचल शिव सूताय श्री वर्धमूर्त नमो नम पूर्ण ब्रह्मा परमा कामे प्रचोदया श्री सद्गुर स्वामी समर्तमारा देवताव्यो नमः मन्त्रपुष्पाञ्जलि समर्पयामि ई सद्गुरु स्वामी समर्तमारा देवताव्यो नमः प्रार्थना प्रार्थनापूर्वाक् नमस्कारं करोमि हरि ओम् तत्स हरि ओम् तत्स हरि ओ तत्स